ओम श्री परमात्मने नमः। दीपप्रज्वालनम्। दीपस्तंभे 27 नक्षत्रेभ्यो नमः। पात्रे अग्नये नमः। अग्निनाग्निरित्यस्य काण्वो मेधातिथिः अग्निर्देवता गायत्री छन्दः। दीपप्रज्वालने विनियोगः। अग्निनाग्निसमेध्यते कविर्गृहपतिर्युवा हव्यवाट्जुह्वास्यः। अग्निनाग्निः इति मन्त्रेण दीपान् उद्दीप्य भूतोच्चाटनम् ईक्षया दिविस्थान् पुष्पक्षेपेण अन्तरिक्षस्थान् पार्ष्णिघातत्रयेण भुवि स्थितान् विघ्नान् उच्चाटयेत् सुधीः। अपसर्पन्तु ये भूता भुवि संस्थिताः ये भूता विघ्नकर्तारः ते नश्यन्तु शिवाज्ञया। इति भूतान् उच्चाट्य नाराजमुद्रया 10 दिग्बन्धनं कृत्वा सर्वविघ्ननिवारणार्थम् पान्त्वस्मान् पुरुहूतवैरिबलवन् मातङ्गमाद्यद्घटा कुम्भोच्चाद्रिविपाटनाधिकपटुप्रत्येकवज्रायिताः। श्रीमत्कण्ठीरवास्य प्रददसुनखरा दारितारादिदूरप्रध्वस्तध्वान्तशान्तप्रविततमनसा भाविता नाकिवृन्दैः। लक्ष्मीकान्तसमन्ततो विकलयन्नैवेशितुस्ते समम् पश्याम्युत्तमवस्तु दूरतरतोपास्तं रसो योष्टमः। यद्रोषोत्करदक्षनेत्रकुटिलप्रान्तोत्थिताग्निस्फुरत् खद्योतोपमविस्फुलिङ्गभसिदा ब्रह्मेशशक्रोत्कराः। इति श्लोकद्वयं पठित्वा देवप्रार्थना। वेदिकायाः अग्रे तिष्ठन् देवस्य अभिमुखो अर्चकः कृताञ्जलिपुटो भूत्वा विनयानदकन्धरः कायिकान् वाचिकान् दोषान् मानसानपि सर्वदा वैष्णवद्वेषहेतून्मे भस्मसात् कुरु माधव। इति सम्प्रार्थ्य ओम।